त्वन्नः त्वम्हिमन्यो विभूत्योया स्वयम्भूद्भावोऽभिमातिशाः विश्वदर्शनिश्वरिस्सहावदस्मात्वजकृतनादिः भागस्तन्नवपरेतोऽस्मिदभकृत्वा दर्शस्य प्रदेतः अयन्ते अस्युपमेख्यर्वान् प्रतीतेन सहुरे विश्वधायः मन्यो वज्रन्नभिमामाववृत्स्वहना वदस्योऽन्ददपोऽध्यापे अभिप्रेहि दक्षिणतो भवामेधा वृत्राणि जङ्घना बभूरि जुहोमिते धरुणम् मध्वो अग्रमुभावुपांशु प्रथमाभिभावा त्वया मन्यो सरधमारुजन्तो अर्षमाणासो दृशितामरुत्वः तिग्मेशवायुधारम् दिशानाभिप्रयो धुनरो अग्निरूपाः अग्निरिव मन्यात्विषितः सहस्वरेणानीर्नः सहुरे हूतयेधि हत्वा यशत्रून् विभजस्व वेदो निमानो विमृधो नदस्व सहस्वमन्यो अभिमानिमस्मे रुजन् रुनन् प्रमुरनन् शत्रूनो युग्रन्थे पाजो नन्वारुरुद्धे वशीवसन्नयसजेकजत्वम् एको बहूनामसि मन्यवीलितो विषं युतये संधिजाति प्रकृत्तरुक्तया ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रम् धारयताम् ध्रुवम् ध्रुवेण हविषा तस्मै देवादिब्रवन्न अयम् च ब्रह्मणस्पतिः पर्वतजिवा विचाचलिः इन्द्रजिवेह ध्रुवस्तिष्ठा इह राष्ट्रमुधारय अभितिष्ठपृतन्यतः अधरे सन्तु शत्रवः इन्द्रजिवौ वृत्रः तिष्ठा अपः क्षेत्राणि सञ्जयन् इन्द्रयेण मदे धरतु देवेजुषता कांसोऽस्मिताम् हिरण्यप्राकाराणाम् ज्वलन्तीम् धृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् तामिहोपक्वये श्रियो चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके वजुष्टामुदारा ताम् पद्मिनीमीम् शरणमहम् प्रपद्ये लक्ष्मीर्मे नश्यताम् ताम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुरन्तु मायात्तरायास्य वाक्या अलक्ष्मीः उपैतुमान् देवसखकीर्तिश्च मणिनाथः प्रातर्भूतोऽस्ति राष्ट्रेऽस्मिन् कीर्तिवृद्धिम् क्षुत्पिपाशामलाम् ज्येष्ठावलक्ष्मीर्नाशयाम्यहो अभूतिमथवृद्धिम् च सर्वान् निर्नुदवे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टाङ्गलिन्दमूरि तारक रामाराव ट्रस्ट भवन शंकुस्थापन महोत्सव शुभकर्मणि संभवत्यपि मंत्रलोपे तंत्रलोपे क्रियालोपे भक्तिलोपे शक्तिलोपे शतमानं भवति शताय पुरुषस्येन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति श्रीकान्ताय कल्याणनिधयेर्धरेद्धिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् शुभगुं शुभम्